सर्वेभ्यो नमस्कारः। वेद संस् वेद संस्कृत समित्या आयोजित अस्माकं सनातनधर्मस्य विषये कार्यक्रमस्य अद्य 23 प्रवचनमस्ति। अद्यतनप्रवचनम् अस्तु। यथा यदा यथा वयं कुर्मः, प्रत्येकस्मिन् कार्यक्रमे प्रप्रथमं भारतमातुः प्रति भक्ति प्रदर्शनं कर्तुं वन्दे मातरं गायामः। तदनन्तरम् अस्माकं सनातनधर्म प्रार्थना श्लोकानि गायामः। तदनन्तरम् अस्माकं प्रवचनस्य आरम्भं भविष्यति। अस्तु। वन्दे मातरम् वन्दे मातरम् सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरं वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुर भाषिणी सुखदां वरदां मातरम् वन्दे मातरम् वन्दे मातरम्। ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन् नोतिभिः सीदसादनम्। ओम श्री महागणाधिपतये नमः। ओम प्रणो देवी सरस्वती वाजेभिर्वाजिनीपति धीनामवित्र्यवतु। ओम श्री महासरस्वत्यै नमः। हरिः ओम। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ओम शांति शांति शांतिः। मातृदेवो भव पितृदेवो भव आचार्य देवो भव
अतिथि देवो भव। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। अस्तु। नूतन जनानां प्रति पुनरेकवारम् अस्माकम् अद्यतन वक्तारः परिचयवाक्यानि वदामि। अद्यतन वक्ता आगमशास्त्रज्ञः, त्रिशताधिक देवालय प्रतिष्ठापकः, संस्कृतभारती तेलंगाणा प्रांत गौरवाध्यक्षः, गणपाठी ब्रह्मश्री नरेंद्र काप्रेवर्यः अस्ति। नरेंद्र काप्रेवर्यं महोदयं चरणस्पर्शं कृत्वा प्रसंगस्य आरंभं करोतु इति अहं प्रार्थयामि। प्रणमामि महोदय। हरि ओम। धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः क्रतुकुसुमः मोक्षफलः मधुसूदनपादपो जयति। नमः सर्वेभ्यः। वेद संस्कृति समिति द्वारा समायोजिते सदाचार स्वरूपम् इति चिन्तन मालिकायां क्रमागत भोजन विषयस्य चिन्तनार्थम् अद्य वयं सर्वे पुनः एकवारं समागताः स्मः, उपविष्टाः स्मः। वेद संस्कृत समितेः प्रयत्नः, संकल्पः एवं सर्वे संस्कृत भाषां पठन्तु, वदन्तु, वेदस्य संस्कृतस्य संस्कृतेः स्वरूपं संस्कृतं विना न अवगम्यते। सुलभं संस्कृतं, सरलं संस्कृतं, मधुरं संस्कृतं इति अस्माकं विश्वासः। संस्कृतं सर्वेषां, संस्कृतं सर्वत्र, तदर्थं प्रयासः संभाषणतः शास्त्रपर्यन्तं श्रवण, भाषण, पठन, लेखन क्रमेण संस्कृत ज्ञानम् अस्माभिः प्राप्तव्यम् इति लक्ष्यम्। तत्र संस्कृत श्रवणं मुख्यः अंशः। श्रवणेन संगः भवति, श्रवणेन संस्कारः भवति, श्रवणेन परिचयः भवति, श्रवणेन प्रीतिः वर्धते। आदरः
भक्तिः सर्वेषां मनसि अस्ति, किंच आदरः दूरात् अस्ति। श्लोकपठनं, मंत्रपठनं, मंत्रजपः, रामायण, भारत, भागवत, विष्णु सहस्रनाम, ललिता सहस्रनाम, सौंदर्य लहरी, नारायणीयम इत्यादीनां श्लोकपठन रूपः परिचयः सर्वेषाम् अस्ति, तत्र श्रद्धा अपि अस्ति। किंच रामायणस्य श्लोकार्थं वयं मातृभाषायाम् आंग्लभाषायाम् अनुवादरूपेण पठितुम् इच्छामः। तत्र श्रद्धा कर्तव्या। यथा मातृभाषा पद्यस्य लेखस्य पठनेन पुनः तस्य व्याख्यानं, विवरणम्, अनुवादः न अपेक्षते, तथा रामायण पठनेन भावः अवगतः भवेत्। पुनः तस्य व्याख्यानम्, अनुवादः आवश्यकः न भवेत्। तेन संस्कृतं स्वाधीनं, स्वकीयम्, आत्मसात् भवति। संस्कृतं यदा आत्मसात् भवति तदा आनन्दः, प्रीतिः, ज्ञानम्, संशय लोपः, शंका निर्मूलनम् सर्वं भवति। अतः संस्कृत वेद संस्कृत समितेः अनेकानि कार्याणि, लक्ष्याणि, तेषु एकं संस्कृत पठनं, संस्कृत ज्ञानम्। तदर्थं बलात्कारेण भानुवासरे सर्वे संस्कृतं शृण्वन्तु, सर्वे संस्कृतं वदन्तु, सर्वे संस्कृतं पठन्तु इति प्रयत्नः। तस्मिन् प्रयत्ने सदाचार स्वरूपम् इति विषयं स्वीकृत्य सदाचारस्य परिचयः, संस्कृतस्य परिचयः, कार्यद्वयं साधनीयम् इति एषः उपक्रमः आरब्धः। अस्मिन् उपक्रमे 24तमे भानुवासरे अद्य वयं भोजन विषय अंतर्गतं ज्ञानं गत सप्ताहे
प्राप्तुम् आरब्धवन्तः तस्यैव अनुगमनम् अद्य। तर्हि गतसप्ताहे अस्माभिः किं कृतं, किं दृष्टं, किं चिन्तितं, किं श्रुतं? तर्हि भोजनं कदा कर्तव्यं, कथं कर्तव्यं, तत्र कदा इति अंशस्य चिन्तने कदा न कर्तव्यम् इति विषयः आरब्धः। तर्हि एकादश्यां भोजनं न कर्तव्यम्। तदनु दशम्याम् एकवारं भोजनम्, द्वादश्याम् एकवारं भोजनम्, एकादश्याम् उपवासः। एवं त्रिदिनात्मकम् एकादशी व्रतं द्विविधं भवति। शुक्ल एकादशी व्रतं, कृष्ण एकादशी व्रतं। तत्र शुक्ल एकादशी व्रतं नाम चैत्र वैशाख ज्येष्ठ आषाढ़ श्रावण भाद्रपद आश्विन कार्तिक मार्गशीर्ष पौष माघ फाल्गुन अधिक मासम् एवं त्रयोदशानां मासानां शुक्लपक्षेषु या एकादशी तिथिः भवति तत्सम्बद्धं व्रतं सर्वेषां नित्यं। तत्र शाक्ताः, वैष्णवाः, गाणपत्याः, स्मार्ताः, मध्वाः सर्वे संगृहीताः भवन्ति। अवश्यं प्रत्येकेन मनुष्येण एकादशी व्रतं कर्तव्यम् एव। कृष्ण पक्ष एकादशी व्रतं काम्यम् अनित्यम् इति तत्र प्रतिपादितम्। वैष्णवानां कृष्ण एकादशी व्रतम् अपि नित्यम्, अन्येषां काम्यं भवति। तर्हि एकादशी दिने उपवासं कर्तुं यः अशक्तः तस्य प्राणधारणं जीवरक्षणं कथं? तदर्थम् उपवास दिवसे किं स्वीकर्तव्यं तद्विषये अपि चर्चा आसीत्, चिन्तनम् आसीत्। यथा पयः, फलानि, मूलानि, तक्रम्, इक्षुरसः एतैः पदार्थैः एकादशी व्रतलोपः न भवति। तत्र काचन शंका, प्रश्नः, पूर्वपक्षः। एकादशी दिने यदि श्राद्धम् आगच्छति, पितुः श्राद्धम् अथवा मातुः श्राद्धम् अथवा अन्यत् श्राद्धम्, तर्हि कथं श्राद्धस्य आचरणम् अनुष्ठानम् एकादशी दिने? तस्य विषयस्य अद्य क्रमशः वयं पश्यामः। तत्र वदन्ति महर्षिः देवलः एवं स्मारयति, उपवासो यदा नित्यः श्राद्धं नैमित्तिकं भवेत्
उपवासं तदा कुर्यात् आघ्राय पितृसेवितम्। उपवासः नित्यः, श्राद्धं नैमित्तिकम्। एवं स्थितौ उपवासस्य प्राधान्यं, नाम उपवासः एव कर्तव्यः। तर्हि श्राद्धस्य गतिः का? तर्हि आघ्राय पितृसेवितम्। पितृप्रसादः श्राद्धशिष्टं यत् अन्नं तस्य अवघ्राणं कृत्वा तत् गोभ्यः देयम्। तदेव धर्मसिन्धौ वदन्ति, उपवासदिने श्राद्धप्राप्तौ श्राद्धशेष सर्वान्नेन एकं पात्रं परिषिच्य तत्सर्वान्नावघ्राणं कृत्वा गवादिभ्यो दद्यात्। उपवास दिवसे यदा श्राद्धम् आगच्छति, श्राद्धशेष सर्व अन्नपदार्थाः एकस्मिन् पात्रे परिषिच्य सर्वपदार्थ समेतस्य अन्नस्य अवघ्राणं कृत्वा केवलम् अवघ्राणेनैव पितृप्रसादसेवनम् अनन्तरं तत्सर्वमपि श्राद्धशेषम् अन्नं गवे, नद्याम्, अग्नौ, भूमौ बुभुक्षिताय वा देयम्। एवं प्रकारेण तत्र विधि। अग्रे वदन्ति कन्दमूलफलाहारादि अनुकल्पेन उपवासकर्त्रा स्वभक्ष्यस्यैव फलादेः पितृब्राह्मणपात्रेषु परिवेषणपूर्वकं तच्छेषभक्षणं कार्यम् इति। द्वितीयः विषयः एवं वदन्ति, सर्वे सम्पूर्णम् उपवासं कर्तुं न प्रभवन्ति। उपवासदिवसे अपि कन्दानां, फलानां, मूलानां भक्षणं कुर्वन्ति। तादृशः यः उपवासकर्ता सः यत् उपवासदिवसे भुञ्जते तानि फलानि, तानि मूलानि, ते कन्दाः, पयः, दधि, एतत् सर्वं स्व आहारयुक्तपदार्थजातं पितृभ्यः, ब्राह्मणेभ्यः, देवेभ्यः समर्पणीयम्। अनन्तरं तस्यैव कन्दमूलफलपय इक्षुरसादीनां शेषपदार्थानां भक्षणं कार्यम्। एवं द्वितीयः पक्षः। एवं एकादशी व्रतविषये उक्त्वा अन्यानि अपि व्रतानि भवन्ति। केषाञ्चन प्रदोषव्रतं भवति, केषाञ्चन चतुर्थी व्रतं भवति, केषाञ्चन अष्टमी व्रतं, पञ्चमी व्रतं, शनिवारव्रतम्, एवमपि व्रतानि भवन्ति। तेषां व्यवस्था कीदृशी तद्विषये वदति। चतुर्थ्यादिरात्रिव्रतेषु दिवाशेष आघ्राणं कृत्वा रात्रौ पूजां विधाय फलमूलादिकं भक्षयेत्। उदाहरणं,
संकष्टचतुर्थी व्रतं बहवः आचरन्ति। दिवा भोजनं न कुर्वन्ति, रात्रौ भोजनं कुर्वन्ति। श्राद्धं तु दिवा भवति। तर्हि किं कर्तव्यं? तर्हि दिवसे श्राद्धानन्तरं श्राद्धशेषस्य अवघ्राणेन पितृप्रसादं स्वीकृत्य तथैव संस्थाप्य यथा नियमं सायंकाले स्नानं संध्यावन्दनादिकं कृत्वा संकष्टव्रतांगत्वेन रात्रौ विनायकपूजनं चन्द्रपूजनं कृत्वा सर्वम् अन्नं निवेद्य अनन्तरं पारणा कर्तव्या। एवं प्रकारेण रात्रौ भोजनस्य तस्मिन् दिने उपवासस्य च निषेधः। उपवासनिषेधे तु भक्ष्यं किञ्चित् प्रकल्पयेत्। यदि उपवासस्य निषेधः तर्हि तत्र किञ्चित् भक्ष्यं प्रकल्पयेत् इति वचनेन फलमूलादीनां भक्षणं तु विहितमस्ति। एवं संस्काररत्नमालायां प्रतिपादितम् अस्ति। एवमुक्त्वा अग्रे तर्हि त्रिदिनात्मकं यत् एकादशी व्रतं तर्हि दशम्यां किं कर्तव्यं, किं भोक्तव्यं, किं न कर्तव्यं, किं न भोक्तव्यं तस्मिन् विषये कूर्मपुराणस्य वचनम् अत्र दर्शयन्ति। अस्माभिः स्मरणीयं भवति। कांस्यं मांसं मसूरांश्च पुनर्भोजन मैथुने द्यूतम् अत्यम्बुपानञ्च दशम्यां सप्त संत्यजेत्। अनेन कूर्मपुराणवचनेन दशम्यां सप्त पदार्थानां सेवनं न कर्तव्यं, कर्म न कर्तव्यं। यथा कांस्यपात्रे भोजनं न कर्तव्यं, मांसादिकं न स्वीकर्तव्यं, मसूरादिधान्यं न स्वीकर्तव्यं, द्वितीयवारं भोजनं न कर्तव्यं, स्त्रीसङ्गः मैथुनं न कर्तव्यं, द्यूतक्रीडा न कर्तव्यं, पुनः पुनः जलपानम् अत्यम्बुपानं तदपि न कर्तव्यम्। एवं सप्त नियमाः दशमी दिवसे विहिताः सन्ति। तथा द्वादशी व्रतं द्वादश्यां कथं कर्तव्यं? तत्र बृहस्पतिवचनम् एवमस्ति। दिवानिद्रां परान्नञ्च पुनर्भोजनमैथुने क्षौद्रं कांस्य आमिषं तैलं द्वादश्याम् अष्टवर्जये। सप्तम्या दशम्यां सप्तानां त्यागः निषेधः, द्वादश्याम् अष्टानां निषेधः। ये पूर्वं सप्त दशम्याम् उक्ताः ते सर्वे सन्त्येव। तत्र क्षौद्रम् इति एकं, तैलम् इति एकम् अत्र अधिकम्। अत्र द्यूतस्य निषेधो नास्ति। एवं प्रकारेण द्वादशी नियमाः कथिताः।
काम्यव्रते यथा पारणं भवति नित्यव्रते अपि पारणं कर्तव्यम् इति पुरुषार्थचिन्तामणौ प्रतिपादितमस्ति। कदाचित् द्वादशी अल्पा भवति, अनन्तरं त्रयोदशी आगच्छति, तर्हि किं कर्तव्यम्? तर्हि ब्राह्मे मुहूर्ते उत्थाय ब्राह्ममुहूर्त प्रभृति मध्याह्नपर्यन्तं याः क्रियाः ये धर्माः अनुष्ठेयाः नाम प्रातस्नानं, प्रातस्सन्ध्यावन्दनं, प्रातरौपासनं, देवपूजनं, तदनन्तरं ब्रह्मयज्ञः, वैश्वदेवः, पञ्चमहायज्ञाः, एतत् सर्वमपि अपकृष्य किञ्चित् लघु कृत्वा मध्ये विरामम् अकृत्वा क्रमशः एव सर्वं शीघ्रं समाप्य द्वादशी मध्ये एव यावत् द्वादशी न समाप्यते तावता पारणा कर्तव्या। नाम द्वादशी समापनात् प्रागेव सर्वाः क्रियाः सम्यक् आचरित्वा अनुष्ठीय भोजनं कर्तव्यम्। अयं विषयः पद्मपुराणे एवं प्रतिपादितः अस्ति। यदा भवति स्वल्पापि द्वादशी पारणादिने उषः काले द्वयं कुर्यात् प्रातर्माध्याह्निकं तदा। यदा स्वल्पा द्वादशी पारणादिने भवति तदा उषः काले प्रातराह्निकं माध्याह्निकं च कृत्वा पारणं कर्तव्यम्। नारदपुराणे अपि एवमस्ति। अल्पायाम् अथ विप्रेन्द्र द्वादश्याम् अरुणोदये स्नानार्चनक्रियाः कार्याः दानहोमादि संयुताः। अरुणोदय समये एव मध्याह्ने क्रियमाणाः सर्वाः क्रियाः अपकर्षेण कृत्वा पारणं कर्तव्यम्। तत्र अग्निहोत्रहोमस्य नापकर्षः, अन्यासां क्रियाणाम् अपकर्षः भवतु, किञ्च अग्निहोत्रहोमस्य अपकर्षः न कर्तव्यः। एवं श्राद्धस्य अपि अपकर्षः न कर्तव्यः, यतोहि रात्रौ श्राद्धस्य निषेधः। नित्यश्राद्धं तु भवतु। एवं पारणाविषये उक्त्वा तर्हि एकादश्यां द्वादश्यां किं कर्तव्यं? तर्हि नारदपुराणे एवमस्ति। पञ्चामृतेन संस्नाप्य एकादश्यां जनार्दनं, द्वादश्यां पयसा स्नाप्य हरिसारूप्यमश्नुते। जनार्दनस्य पूजनं पञ्चामृतस्नपनपूर्वकम् एकादश्यां कर्तव्यम्। द्वादश्यां पयस्नपनपूर्वकं जनार्दनस्य आराधनेन हरेः सारूप्यं प्राप्नोति इति। तथैव अग्रे वदन्ति, ब्राह्मणान् भोजयेत् शक्त्या द्वादश प्रयतेन्द्रियः, शक्त्या च दक्षिणां दद्यात्, वस्त्राणि आभरणानि च।
शक्त्यनुसारं द्वादश्यां प्रयत्नपूर्वकं संयमेन द्वादश ब्राह्मणानां भोजनं दक्षिणावस्त्र आभरणपूर्वकं कर्तव्यम्। तथा स्कंदपुराणे अपि एकादशी व्रतविषये एवमस्ति। एकादश्याम् उपोष्य अथ यः अश्नाति द्वादशी दिने नैवेद्यं तुलसीमिश्रम् हत्याकोटिविनाशनम्। यः मनुष्यः एकादश्याम् उपवासं कृत्वा द्वादशी दिने तुलसीमिश्रं नैवेद्यं स्वीकरोति अश्नाति तस्य कोटिहत्यापातकं नश्यति। संकटकाले श्राद्धप्रदोषादिव्रते च तीर्थजलेन पारणं कार्यम्। द्वादश्यां श्राद्धमस्ति अथवा प्रदोषः अस्ति, प्रदोषव्रतमपि कर्तव्यम्। तर्हि भोजनस्य अवकाशः नास्ति, यतोहि अग्रे त्रयोदशी आगच्छति। तर्हि किं कर्तव्यं? तीर्थजलेन पारणं कार्यम्। केवलं तीर्थप्राशनं, भगवच्चरणामृतं तीर्थम्। चरणं पवित्रं विततं पुराणं येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूताः अतिपाप्मा नमरातिन्तरेम इति वेदवचनं। तथैव पुराणवचनं गांगं वारि मनोहारि मुरारि चरणच्युतं त्रिपुरारि शिरश्चारि पापहारि पुनातु माम्। एवं तीर्थजलप्राशनं तेनैव पारणं कार्यम्। अयं विषयः देवलः ऋषिः एवं वदति। संकटे विषमे प्राप्ते द्वादश्यां पारयेत् कथम् अद्भिश्च पारणं कुर्यात् पुनर्भुक्तं न दोषकृत्। यतः वेदः अपि वदति आपो वा अशितम् अनशितं चेति। यः जलपानं करोति तत् अनशितम् एव। एवं प्रकारेण अस्मिन् विषये इतोपि अनेके सूक्ष्माः अत्र प्रतिपादिताः सन्ति। प्रकृतम् अनुसरामः। यः विषयः आरब्धः तं विषयं क्रमशः अग्रे नेष्यामि। भोजनं कदा कुर्यात्? तर्हि तत्र व्यासवचनम् एवमस्ति। नाजीर्णे भोजनं कुर्यात् कुर्यान्नाति बुभुक्षितः। यदा अजीर्णम् अस्ति तदा भोजनं न कर्तव्यम्, अथवा यदा अतिबुभुक्षा तदा अपि भोजनं न कर्तव्यम्। वैद्यकशास्त्रमपि तस्मिन् विषये वदति। आहारकाले संप्राप्ते यो न भुङ्क्ते बुभुक्षितः तस्य सीदति सद्यः अग्निः निरिन्धन इवानलः। इंधनरहितः अग्निः यथा शांतो भवति एवं भोजन समये यः बुभुक्षितः भोजनं न करोति तस्य जाठराग्निः शांतो भवति। अतः तात्पर्यं किम्?
यदा आहारकालः भवति यदा च उदरे बुभुक्षा भवति तदा भोजनं कर्तव्यम्। अस्मिन् विषये आदित्यपुराणस्य एकं वचनम् अग्रे वदति। न सन्ध्ययोः न मध्याह्ने न अर्धरात्रौ कदाचन। संधिकाले भोजनं न कर्तव्यम्। प्रातः संधिकाले सायं संधिकाले नाम संध्या समये भोजनं न कर्तव्यम्। तथैव अर्धरात्रौ भोजनस्य निषेधः, मध्याह्ने अपि भोजनस्य निषेधः। अपि तु भोजनकालः नाम अपराह्नभागः। यथा अस्माभिः पूर्वं दृष्टं, दिवसस्य पञ्चभागान् प्रकल्प्य तेषु तृतीये दिवसभागे भोजनं कर्तव्यम्। चतुर्थे वा इति विकल्पः। अग्रे विज्ञानेश्वरस्य वचनं दर्शयन्ति। बाल स्ववासिनी वृद्ध गर्भिणी आतुर कन्यकाः संभोज्य अतिथि भृत्यांश्च दंपत्योः शेषभोजनम्। गृहस्वामी यजमानः कदा भोजनं कुर्यात्? तर्हि आदौ एतेभ्यः भोजनं दत्त्वा, के एते? तर्हि बालाः। आदौ बालानां भोजनं, तदनन्तरं विवाहितकन्या पितृगृहे वसति, निमित्तेन वा अन्येन कारणेन वा, तर्हि सा स्ववासिनी, तस्यै आदौ भोजनं दातव्यम्। गृहे वृद्धाः माता पितरौ श्वश्रू श्वशुरौ मातुल मातुलान्यौ पितृव्यानि एवं अन्ये केऽपि ज्येष्ठाः वृद्धाः गृहे सन्ति, तर्हि तेषां भोजनम् आदौ भवति। काचन गृहिणी गर्भिणी कन्या वा स्नुषा वा पत्नी वा भगिनी वा यदि गृहे गर्भिणी अस्ति तर्हि तस्यै आदौ भोजनं देयम्। तथैव आतुरः नाम रुग्णः, रोगग्रस्तः, कश्चन रोगग्रस्तः अस्ति, तर्हि तस्मै आदौ भोजनं दातव्यम्। तथैव कन्यकाः, अविवाहिता कन्या विवाहात् पूर्वं गृहे भवति, तर्हि सा अपि पूर्वं भोजनीया। तथैव अतिथि भृत्याश्च, अतिथीनाम् अपि भोजनम् आदौ एव भवेत्। एतावत्पर्यन्तु सर्वं वयम् अङ्गीकुर्मः। किञ्च अत्र वदन्ति भृत्यांश्च, ये अस्माकं सेवकाः दासाः, तेषाम् अपि भोजनं यजमानभोजनात् पूर्वमेव भवेत्। दम्पत्योः शेषभोजनं, यजमानस्य भोजनं तु सर्वेषां भोजनानन्तरम् एव। धर्मसारे एकं वचनं दर्शयन्ति। एकः सम्पन्नम् अश्नाति वस्तु वासश्च भोजनं शोभनं, यः असंविभज्य भृत्यानां को नृशंसतरः ततः।
नृशंसः नाम दयारहितः, कठोरः, क्रूरः। तर्हि अत्यन्तं कठोरः नाम कः? तर्हि यः सम्पन्नः अस्ति, नाम 10, 12, 15 जनान् भोजयितुं यस्य सामर्थ्यम् अस्ति, किञ्च अन्येभ्यः भोजनं न ददाति, एकः एव स्वादु भुनक्ति, सः कठोरः नृशंसः। वस्तुवासश्च शोभनम्, उत्तमानि वस्तूनि, उत्तमानि वस्त्राणि, उत्तमः आवासः, एतत् सर्वं यः केवलं स्वयमेव अनुभवति, अन्येभ्यः नैव वितरति, ददाति, विशिष्य भृत्यानां ये सेवकाः, तेभ्यः तु उत्तमं वेतनम्, उत्तमं वस्त्रम्, उत्तमानि वस्तूनि, उत्तमानि गृहाणि न ददाति, केवलं स्वयं सर्वम् उत्तमम् इच्छति। तस्मात् अन्यः दुष्टः कः? नृशंसः कः? नाम एषः एव महादुष्टः, एषः एव महाकठोरः इति तात्पर्यम्। व्यासस्यापि वचनम् एवम् अस्मिन् विषये, विघसाशी भवेन्नित्यं, नित्यं च अमृतभोजनः, विघसं भुक्तशेषं तु यज्ञशेषं तथामृतम्। मनुष्यः नित्यं विघसाशी भवेत्, मनुष्यः नित्यं अमृतभोजी भवेत्। तर्हि विघसाशी नाम किम्? भुक्तशेषम्। पूर्वं यः विभागः कथितः खलु, बाल, स्ववासिनी, वृद्ध, गर्भिणी, आतुर, कन्यकाः, अतिथि, भृत्याः, एतेभ्यः भोजनं दत्वा यः शेषं भुनक्ति सः विघसाशी। तर्हि मनुष्यः विघसाशी भवेत्, तथैव मनुष्यः अमृतभोजनः भवेत्। मृतभोजनं नाम किम्? पंचमहायज्ञान् अकृत्वा देवेभ्यः असमर्प्य केवलं यः आत्मपोषणाय, आत्मतुष्टये पाकं पचति, खादति, सः मृतभोजी भवति। यश्च पंचमहायज्ञान् कृत्वा पंचमहायज्ञेषु देवताभ्यः, भूतेभ्यः, पितृभ्यः, मनुष्येभ्यः अन्नं दत्वा, भोजनं दत्वा शेषं भुनक्ति, सः अमृतभोजी। एवं मनुष्यः विघसाशी भवेत्, अमृतभोजी भवेत्। एवं प्रकारेण भोजनस्य कालविषये
चिन्तनम् एतावता समापितम्। इदानीं भोजनस्य फलं किम्? सः विचारः इदानीं आरभ्यते। चित्तशुद्ध्यर्थं शुद्धद्रव्यकृत अन्नं भुञ्जीत। चित्तस्य शुद्ध्यर्थं शुद्धद्रव्यसम्पादितम् अन्नं भुञ्जीत। अस्मिन् विषये व्यासस्य वचनं दर्शयन्ति। अभक्ष्यस्य निवृत्तौ तु विशुद्धं हृदयं भवेत्। आहारशुद्धौ चित्तस्य विशुद्धिर्भवति स्वतः। यः अभक्ष्य भक्षणं न करोति, अभक्ष्य भक्षणात् निवर्तते, तस्य विघसाशिनः अमृतभोजिनः हृदयं विशुद्धं भवति। नित्यं विघसाशी भवेत्, नित्यम् अमृतभोजी भवेत् इति कथितं खलु। तर्हि तस्य फलं किं? तादृशं यः भोजनं करोति तस्य लाभः कः? तर्हि हृदयं विशुद्धं भवेत्, तस्य हृदयं निर्मलं भवति। तत्कथं? तर्हि आहारशुद्धौ चित्तस्य विशुद्धिर्भवति स्वतः। आहारशुद्ध्या स्वतः एव चित्तस्य शुद्धिः भवति इति वेदशास्त्र उपनिषत् प्रतिपादितः मुख्यः धर्मः। तदेव आहारशुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः इति छान्दोग्योपनिषदि श्रूयते। अभक्ष्य भक्षणात् चित्तम् अशुद्धं भवति स्वतः। अशुद्धात् भ्रांति विज्ञानं जायते सुदृढं नृणां, तस्मात् अभक्ष्यं यत्नेन दूरतः परिवर्जयेत्। अभक्ष्य भक्षणेन किं भवति? तर्हि चित्तं स्वतः अशुद्धं भवति। चित्तस्य अशुद्धये अन्यत् किमपि आवश्यकं न भवति। यदि आहारः अशुद्धः भवति, यदि अभक्ष्य भक्षणं भवति, तर्हि अवश्यं चित्तम् अशुद्धं भवति। यदा चित्तम् अशुद्धं भवति तर्हि तस्य परिणामः कः? तत् कथं ज्ञायते? तर्हि अशुद्धात् भ्रांति विज्ञानं जायते। भ्रांतिः निश्चयो न भवति। ज्ञानस्य, विचारस्य, धर्मस्य, कर्मणः निश्चयो न भवति। सर्वथा एवं वा इत्थं वा तथा वा एवं मनः इतस्ततः चलितं भवति। तत्र कारणम् अशुद्ध अन्न भक्षणेन अशुद्धस्य चित्तस्य एषः परिणामः। यदि एषः परिणामः मम जीवने न भवेत् तर्हि मम चित्तं विशुद्धं भवेत्। यदि चित्तं विशुद्धं कर्तव्यं तर्हि आहारः विशुद्धः भवेत्। आहारः विशुद्धः भवेत् तर्हि अभक्ष्य पदार्थानां त्यागः कर्तव्यः। तदेव वदन्ति तस्मात् अभक्ष्यं
यत्नेन दूरतः परिवर्जयेत् प्रयत्नपूर्वकम् अभक्ष्य पदार्थानां परिवर्जनं कर्तव्यम्। एतत् अभक्ष्य भक्षणं षड्विधम् अस्ति। तद्विषये अपरार्क नामके ग्रंथे एवं कथित जाति दुष्टम, क्रिया दुष्टम, काल दृष्टम दुष्टम, आश्रय दुष्टम, संसर्गाश्रय दुष्टम, सहृल्लेखम एवं षड्विध दोषाः अन्नं पदार्थम् अभक्ष्यं कुर्वन्ति। एते दोषाः यस्मिन् पदार्थे यस्मिन् आहारे न भवति तादृशः आहारः स्वीकर्तव्यः। कालाश्रय दूषितं नाम चिरकालमाश्रित्य दुष्टं पर्युषितम् इत्यर्थः। अत्र जाति दुष्टं नाम किं, क्रिया दुष्टं नाम किं, कालाश्रय विदूषितं नाम किं, संसर्गाश्रय दुष्टत्वं नाम किं, शरल्लेखत्वं नाम किं, स्वभावतः दुष्टत्वं नाम किम्, एतत् सर्वमपि विस्तरेण प्रतिपादितमस्ति। क्रमशः वयं पश्यामः। लशुनं गृञ्जनं पलाण्डुं कवकानि वृन्ताकं नालिकालाभु उपेयात् जातिदूषितम्। एते पदार्थाः जातिदूषिताः भवन्ति। क्रियादुष्टं, कालदुष्टं तदपि त्याज्यं भवति। संसर्गदुष्टमपि त्याज्यं भवति। यस्मिन् अन्ने विचिकित्सा भवति इदम् उत्तमं वा अनुत्तमं वा तन्नाम सरल्लेखम्। पीयूषं तु स्वभावतः, पीयूषः नाम अभिनवं पयः, स्वभावतः। प्रसवानन्तरं 10 दिवसपर्यन्तं यत् पयः तन्नाम पीयूषः, अभिनवं पयः। तस्य सेवनमपि न कर्तव्यम्। रसदुष्टं विकाराद्धि रसस्य, विकारैः रसाः अपि दुष्टाः भवन्ति। तादृशाः रसाः अपि अभक्ष्याः। एवम् आदौ जातिदुष्टान् उक्त्वा तस्मिन् विषये एव केचन विशेषाः पराशरमाधवीये एवम् अलाभं गृञ्जनं चैव पलाण्डुं कवकानि च वृन्ताकं नालिशाकाशाकं जानीयात् जातिदूषितम्। एते सर्वे पदार्थाः जातिदूषितपदार्थाः। एतेषामपि त्यागः कर्तव्यः। अस्मिन् विषये आयुर्वेदस्य वचनानि अपि अवश्यं स्मर्तव्यानि। उत्तमः आहारः, दुष्टः आहारः, तामसः आहारः, अभक्ष्याहारः, अस्मिन् विषये आयुर्वेदस्य उपदेशः अपि अङ्गीकर्तव्यः। अत्र अनेकानां पदार्थानां
वर्णनमपि कृतं येषां सेवनं न कर्तव्यमिति। बहूनां पदार्थानाम् अत्र विस्तृता सूचिः अस्ति। यः अधिकं ज्ञातुम् इच्छति सः स्वतन्त्रतया तस्य पठनं कर्तुम् अर्हति। अहं तु अग्रे गच्छामि। कालनिमित्तेन केचन पदार्थाः दूषिताः भवन्ति। यथा कपित्थवृक्षाधः दिवा भोजनं न कर्तव्यम्। रात्रौ दधिभोजनं न कर्तव्यम्। शमे वृक्षसमीपे भोजनं न कर्तव्यम्। सप्तम्यां तिथौ धात्रीफलसमीपे भोजनं न कर्तव्यम्। धात्री नाम आमलकवृक्षः। यतोहि एतेषु स्थानेषु नाम कपित्थछायायां दिवसे शमीवृक्षस्य समीपे तथा च दधिनी सप्तम्यां धात्री वृक्षे फले च अलक्ष्मीः वसति। अतः एतेषु दिवसेषु इदं न कर्तव्यम्। धर्मसारे अपि वदन्ति धात्रीफलं भानुवारे, श्रीफलं शुक्रवासरे, शमीफलं मन्दवारे, श्रीकामी परिवर्धयेत्। यः श्रीकामः सम्पत्तिकामः सः भानुवासरे धात्रीफलं न भुञ्जीत। शुक्रवासरे श्रीफलं न भुञ्जीत। श्रीफलं नाम बिल्वफलमिति केचन, श्रीफलं नाम नालिकेरफलम् इति केचन। यथादेशं व्यवस्था। मन्दवारे शमीफलम्। एतत् सर्वं सम्पत्तिं यः इच्छति सः न भुञ्जीत। एवं अनेके विषयाः अत्र प्रतिपादिताः सन्ति। विशिष्य पयोभक्षणविषये अनेके विशेषाः, अन्ये च केचन विशेषाः षड्विध ये दोषाः तेषां विषये वयं क्रमशः अग्रे अग्रे पश्यामः। अद्य एतावता अहं मम कथनं समापयामि। अन्ये सर्वे अपि स्वविचारान् प्रकाशयन्तु। यथा अस्माकम् अध्यक्षः ब्रह्मश्री आकेला प्रभाकर शर्मा महोदयः इच्छति, प्रत्येकः अपि अत्र इदानीं मया सह 24 जनाः सन्ति। तर्हि एते 24 जनाः सर्वे अपि निमेषद्वयं वा निमेषत्रयं वा अवश्यं संस्कृतं वदेयुः। तदर्थमहम् इदानीं समापयामि। कृपया सर्वे संस्कृतभाषणं कुर्वन्तु इति निवेदनम्। धन्यवादाः। ओम तत्सत्।
कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। जयतु भारतं, जयतु संस्कृतम्। धन्यवादः धन्यवादः महोदय। यत् भवतः आज्ञा अस्ति, प्रभाकरराव महोदयस्य इच्छा अस्ति, तावत् अत्र ये उपस्थिताः जनाः सन्ति, कृपया प्रारम्भं तु संस्कृतमाध्यमेन सम्भाषणं कृत्वा कुर्वन्तु इति अहं प्रार्थयामि। आगच्छन्तु, प्रारम्भं तु अवश्यं संस्कृतेन प्रयत्नं कुर्वन्तु। निमेषं वा निमेषद्वयं वा निमेषत्रयं वा किमपि वक्तव्यं चेत् कृपया किमपि प्रयत्नं करोतु। प्रारम्भं तु मम नाम इति उक्त्वा प्रप्रथमवाक्यम् आरम्भं कुर्वन्तु। सुलभमेव, मम नाम आनन्दकुमारः इत्यपि अस्माकं प्रप्रथम संस्कृत सम्भाषणवाक्यं भवति। आगच्छन्तु, प्रप्रथमं कृपया स्वपरिचयं ददातु। अहं मम स्वपरिचयं ददामि। मम नाम आनन्दकुमारः, अहं भाग्यनगरे वसामि। अहं संस्कृतभारत्याः कार्यकर्ता अस्मि। अहं संस्कृतस्य पठनं पाठनं च करोमि। अस्तु, धन्यवादः। कृपया एकमेकं कृत्वा आगच्छन्तु, स्वपरिचयं ददातु। प्रभाकरराव महोदय, भवतः परिचय अस्तु, मम नाम प्रभाकरः। अहं वेदसंस्कृतसमित्याः अध्यक्षः रूपेण कार्यं करोमि। अहं संस्कृतभारत्याः कार्यकर्ता अस्मि। अहं पूर्वाश्रमे तन्त्रज्ञः आसीत्। बहवः कार्यालये कार्यं कृतवान्। इदानीं संस्कृतभाषा कृते शिक्षणं करोमि। वेदसंस्कृतः वयं चर्चावेदिका चालयामः। वयं वेदवाणी एका पत्रिका चालयामः। वयं सनातनधर्मविषये धर्मविषये कक्षां चालयामः। 3 मास कक्षा, 3 मासानि कक्षा चालयामः। मासाः कक्षा चालयामः। 3 मासाः कक्षा चालयामः। भवन्तः आगच्छन्तु। अस्माकं अस्मिन् कार्यक्रमे मां योजनं कुर्वन्तु इति प्रार्थयामि। अत्र अद्य प्रति रविवासरे भानुवासरे वयम् इति चिन्तयामः, सर्वेभ्यः ये जनाः संस्कृतभाषा सम्भाषणं कर्तुम् इच्छन्ति, ते अवकाशं नीत्वा किञ्चित् वाक्यरचनां कृत्वा अभ्यासं कुर्वन्तु इति मम प्रार्थना। प्रथमं भवतः नाम वदन्तु, कुत्र वसति इति वदन्तु, किं कार्यं कुर्वन्ति इति वदन्तु। भवतः पुत्रस्य नाम किमस्ति इति वदन्तु, पुत्रिकायाः नाम किमस्ति इति वदन्तु। भवान् कार्यक्रमस्य नाम किमस्ति, कार्यालयस्य नाम किमस्ति इति वदन्तु। भवान् किमपि तीर्थयात्रा कृतवान् वा तस्य विषये वदन्तु। भवान् प्रातः कदा उत्तिष्ठन्ति इति वदन्तु। प्रातः तः सायन्त्रं पर्यन्तं
किं कुर्वन्ति इति वदन्तु। किमपि विषयं नीत्वा वाक्यरचना कुर्वन्तु। वाक्यरचना अर्थात् किमस्ति? कर्ता कर्म क्रिया। कार्यं प्रथमं नीत्वा किमपि कार्यमस्ति। खादामि। कः खादामि? अहं खादामि। सः खादति। त्वं खादसि। तथैव क्रिया नीत्वा क्रियस्य क्रियापदस्य कर्तृपदस्य योजनं कुर्वन्तु। तथैव वाक्यं भवति। अति सुलभमस्ति। तथैव भवतः अभ्यासं कुर्वन्तु। इति कक्षा एतादृशः विषयं नीत्वा वयं चालयामः। अवकाशम् उपयोगं कुर्वन्तु इति मम प्रार्थना। धन्यवादः महोदय। अहं प्रप्रथमम् आह्वयामि VS लक्ष्मी महोदयं। महोदये कृपया आगच्छन्तु, स्वपरिचयं ददातु। भवती अहं जानामि किञ्चित् संस्कृतं जानाति एव, कृपया स्वपरिचयं ददातु। VS लक्ष्मी महोदय। अन्य कोऽपि अग्रे आगच्छन्तु। अन्म्यूट् करणीयम् इति महोदय उक्तवती, किमर्थम्? अन्म्यूट् कर्तुम् आवश्यकं स्यात्। बाबू महोदय सर्वेभ्यः अन्म्यूट् करोतु। नमो नमः सर्वेभ्यः। अस्तु। अहं प्रतिपदातिथ्यां कूष्माण्ड न खादामि। आवळा मराठी भाषायाम् आवळा वदन्ति, अहं न जानामि संस्कृते। अनन्तरं महोदय संस्कृते कूष्माण्डमेव। आवळा आवळा गूस्बेरी। काप्रेवर्य वक्तुं काप्रेवर्य महोदय एव मराठी जानन्ति। अस्तु, स्वपरिचयं ददातु महोदय कृपया। मम नाम VS लक्ष्मी। अहं पुणे नगरे वसामि। किं करोति? संस्कृतविषये किमपि न करोमि। गृहे अस्मि। आम्। संस्कृत अभ्यासार्थं किं कृतवती? अहं वार्ता शृणोमि। वार्ता शृणोमि। किमपि परीक्षा उत्तीर्णा भवतु वा? महोदय संस्कृतभारत्याः परीक्षाः न लिखितवती? न ददामि न ददामि। न लिखितवती वा? न लिखति। मम शालायां संस्कृतं नास्ति, अतः अहं अद्य पठनं करोमि, अनन्तरं चिन्तयामि। संस्कृतभाषा अस्माकं कक्षा अस्ति खलु? कक्षाम् आगच्छतु। रात्रौ 7-8 भविष्यति। आगामि मार्च 11 दिनतः आरम्भं भविष्यति। परीक्षा दातुं न इच्छामि, अनन्तरं चिन्ता मास्तु। परीक्षा कृते मा पठतु। संस्कृतभाषणं, संस्कृतसम्भाषणं, संस्कृतं ज्ञातुम् इच्छा अस्ति चेत् ज्ञातुम् आवश्यकमस्ति। अस्तु, अद्य लक्ष्मी महोदये अद्य किं विषये काप्रे महोदय उक्तवान्? किं खादनीयं किं न खादनीयम् इति उक्तवान्। उक्तवान्। सम्प्रदायविषये उक्तवन्तः। सम्प्रदायविषये उक्तवन्तः खलु? सम्प्रदायविषये उक्तवन्तः। कदा खादनीयं, किं खादनीयम्, एकादशीव्रतं किमस्ति इति उक्तवन्तः खलु? आम्।
अष्टम्या नारकेल्यं न खादनीयम्। अत्र एकः पुस्तकविषये परिचयं कृतवन्तः। तत्र पुस्तकस्य नाम किम्? संस्कृत रत्नाकरं, संस्काररत्नाकरं इति पुस्तकम् उक्तवन्तः। कोऽपि अग्रे ज्ञातुम् इच्छन्ति तत् पुस्तकं नीत्वा पठन्तु इति अपि उक्तवन्तः खलु? आम् आम् इति वदतु। आम् उक्तवन्तः कृपा काप्रे महोदय गुरुजी उक्तवन्तः इति वदतु। अस्तु, धन्यवादः लक्ष्मी महोदय। धन्यवादः महोदय। धन्यवादः। अनन्तरं कोऽपि वक्तुम् इच्छन्ति चेत् कृपया अन्म्यूट् कृत्वा आगच्छन्तु। अहं वक्तुमिच्छामि महोदय। आं महोदय, आगच्छन्तु, वदन्तु। मम नाम शीला शेखरः। अहं चेन्नै नगरे वसामि। अहं 64 वयस्का। अहं तरणं करोमि, धावनं, द्विचक्रिकाचलनम् अपि करोमि। अतः सर्वे मह्यं क्रीडाकारिणी इति जानाति। अहं संस्कृतभारत्याः कोविदपर्यन्तं पठितवती। परीक्षा महोदय कृपया दर्शनं ददातु। ओ आम्, अहम् इदानीम् अहं चलति रोड् कुत्रापि चलामि, अतः बहु शब्दम् आगच्छति। अस्तु, अस्तु, वीडियो स्थापयतु। उत्तमम्। प्रतिवारम् अहम् अत्र आगच्छामि, बहूनि विषयानि ज्ञातवती। अद्यापि बहु विषयानि ज्ञातवती। अहं किमपि न जानामि, एतत् सर्वं करणीयं, किं खादनीयम्, अतः बहु उपयोगकरम् अभवत्। धन्यवादः महोदय। उत्तमप्रयोगमस्ति। धन्यवादः महोदय, नमस्कारः। धन्यवादः, नमस्कारः। अस्तु, अनन्तरं कृपया कोऽपि आगच्छन्तु। संस्कृतभाषाविषये अहम् एकं वदामि। सर्वेभ्यः ये जनाः संस्कृतपरीक्षा दत्तवन्तः, तान् कृते वा अन्यजनाः कृते वा किञ्चित् विषये अहं वदामि। प्रथमा विभक्ति, द्वितीया विभक्ति, तृतीया विभक्ति, चतुर्थी विभक्ति, पंचमी विभक्ति, षष्ठी विभक्ति, षष्ठी विभक्ति तथैव सप्तविभक्त्याः सन्ति खलु। सप्तविभक्त्याः कदा प्रयोगं कुर्वन्ति इति विषये किञ्चित् ज्ञातुम् आवश्यकमस्ति वाक्यरचना कृते। शब्दप्रयोगं कथं प्रयोगं कुर्मः इति अवगाहना आवश्यकमस्ति। क्रिया अर्थात् कार्यमस्ति, किमपि कार्यमस्ति। सो कर्ता कर्म क्रिया वाक्यं भवति। वाक्ये शब्दाः कथम् उपयोगं कुर्मः इति एव विभक्त्याः प्रयोगमस्ति। विभक्त्याः प्रयोगं किमपि शब्दं नीत्वा शब्दं नीत्वा कथं प्रयोगं कुर्मः, किमर्थं सः शब्दः उपयोगं कुर्मः इति ज्ञातुम् आवश्यकमस्ति। यदि रामः शब्दम् अस्ति, रामः शब्दं प्रथमा विभक्ति अस्ति। यदि रामः कार्यं करोति तदेव प्रथमा विभक्तिरूपेण कार्यं उपयोगं कुर्मः। रामः पठति, तत्र रामः शब्दं प्रथमा विभक्तिरूपेण उपयोगं कुर्मः। रामः कार्यं करोति, अत्र करोति कार्यं कथं कः करोति, रामः करोति। तो तत्कारणात् रामः कर्तरूपेण प्रथमाविभक्तिरूपेण कार्यम् उपयोगं कर्तुम् आवश्यकमस्ति। यदि रामः उपरि किमपि कार्यं चलति
चेत् अर्थात् कर्म भवति चेत् रामः कर्मरूपेण उपयोगं कुर्मः चेत् तदैव रामशब्दं द्वितीयाविभक्त्याम् उपयोगं कर्तुम् आवश्यकम्। सो अहं रामं पश्यामि। रामः अत्र किमस्ति? रामः अत्र कार्यं कर्म अस्ति। रामः उपरि पश्यत् कार्यं चलति। अहं पश्यामि। कं पश्यामि? रामं पश्यामि। सो रामः शब्दः का विभक्त्याम् उपयोगं कुर्मः? द्वितीयाविभक्त्याम् उपयोगं कुर्मः। रामः रावणं वदति। रावणशब्दं द्वितीयाविभक्तिरूपेण उपयोगं कुर्मः। रामः शब्दं प्रथमाविभक्तिरूपेण उपयोगं कुर्मः इति व्याकरणरूपेण नामानि अन्यमस्ति, परन्तु सामान्यतः कथम् अवगाहना कर्तव्यम् इति अहं वदामि। यदि रामः शब्दं कार्यं करोति प्रथमाविभक्तिरूपेण उपयोगं कर्तुम् आवश्यकम्। यदि रामः शब्दं कर्म भवति तत्समये द्वितीयाविभक्तिरूपेण उपयोगं कर्तुम् आवश्यकम्। यदि रामः सहायं करोति, रामेण सह सीता अरण्यं गतवती, अत्र रामः किम् अभवत्? सहायरूपेण कार्यं करोति। कार्यं गतवती का गतवती? सीता गतवती। कार्यं क्रिया का करोति? क्रिया सीता करोति। सीता अरण्यं गतवती सीता। परन्तु रामस्य किमस्ति? रामस्य स्थानं किमस्ति? सहायरूपेण अस्ति। रामेण सह अर्थात् रामशब्दं तृतीयाविभक्त्याम् उपयोगं कुर्मः। अस्तु। यदि रामः किमपि स्वीकरोति, रामाय नमः, रामः नमस्कारं स्वीकरोति, सो रामशब्दं चतुर्थीयाविभक्त्याम् उपयोगं कुर्मः। रामाय नमः। सो रामः शब्दं स्थानं किमस्ति? स्वीकरोति। रिसीवं करोति, स्वीकरोति। रिसीवर् है, रिसीवर् स्थाने अस्ति। रामः रिसीवर् स्थाने अस्ति। प्रथमाविभक्ति कर्तस्थाने अस्ति, द्वितीयाविभक्ति कर्मस्थाने अस्ति, तृतीयाविभक्ति सहायरूपेण अस्ति, तृतीयाविभक्ति रिसीवर् स्वीकर्तृरूपेण अस्ति। पंचमी विभक्ति रामतः किमपि सपरेशन् भवति। रामः किमपि त्यजति, रामतः किमपि आगच्छति, बहिः आगच्छति। रामतः अहं पुस्तकं स्वीकरोमि। पुस्तकं कुतः आगच्छति? पुस्तकं रामतः आगच्छति। रामात् आगच्छति। रामतः रामात् आगच्छति। फलं पतति। फलं कुतः पतति? वृक्षात् पतति। वृक्षशब्दं पञ्चमीविभक्त्याम् उपयोगं कर्तुम् आवश्यकम्। तथैव पञ्चमीविभक्ति सपरेशन् भवति। किमपि सपरेशन् भवति चेत् तत् शब्दस्य प्रयोगं पञ्चमीविभक्ति कर्तुम् आवश्यकम्। रामात् पुस्तकं स्वीकरोमि। रामात् सर्पात् महिलाः बिभ्यन्ति। सो भयं कुतः आगच्छति? सर्पात् आगच्छति। सिंहात् गजः त्रस्यति। भयं कुतः आगच्छति? कुतः आगच्छति? सिंहतः भयम् आगच्छति, बीभत्सः आगच्छति, तत्कारणात् गजः त्रस्यति। सो पंचमी विभक्ति सपरेशन् अस्ति। षष्ठी विभक्ति कथम् उपयोगं कुर्मः? रामस्य किमपि वस्तु वक्तुम् आवश्यकम्। अहं रामस्य पुत्रविषये वक्तुम् आवश्यकम्। सो पुत्रः कस्य पुत्रः? रामस्य पुत्रः। रामः पुत्रः रिलेशन् अस्ति, सम्बन्धमस्ति। सो रामस्य किमपि वस्तु किमपि विषयं वक्तुम् इच्छन्ति। रामस्य हस्तः, रामस्य शिरः, रामस्य उरः, रामस्य पादः, लैक् तथैव रामस्य किमपि वस्तु
वक्तुमिच्छति चेत् षष्ठीविभक्तिप्रयोगं कुर्मः। ఇగో अर्थात् रिलेशन् सम्बन्धं। పాడు చేస్తావు ఇట్లా सप्तमी विभक्ति कदा भवति? చేస్తున్నావు కదా పీకేస్తావు सप्तमी विभक्ति यदा वयं ఎక్కడ ఉంటావు మరి रामः आधारभूतं भवति। आधारं रामे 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 सद्गुणानि सन्ति। सद्गुणानि कृते रामः आधारः। यदा रामः आधारः रामशब्दं सप्तमी प्रयोगं कर्तुम् आवश्यकम्। वीणावादने निपुणः, सः निपुणः। कस्मिन् विषये निपुणः? वीणावादने निपुणः। सो वीणावादन शब्दं सप्तमी प्रयोगं कर्तुम् आवश्यकम्। सो सप्तमी प्रयोगम् आधारभूतं वक्तुम् इच्छन् चेत् उपयोगं कुर्मः। तथैव प्रति एकशब्दं सप्तविभक्त्यां सम्यक् अवगाहना भवति चेत् वाक्यरचना सुलभा भवति। प्रथमविषयं ज्ञातुम् आवश्यकं, किमपि वाक्यं रचना कुर्मः चेत् कर्ता कर्म क्रिया कथं योजनं कर्तुम् आवश्यकं ज्ञातुम् आवश्यकम्। प्रथमं क्रिया, तदनन्तरं कर्ता कर्म नीत्वा प्रयोगं कुर्मः इति विषयं किञ्चित् उक्त्वा अहम् अद्य समापयामि। आगामि कक्षायां किमपि अन्यं विषयं नीत्वा सम्भाषणं कुर्मः। इदानीं कोऽपि भवतः नाम वदतु, भवान् किं कार्यं करोति इति वदतु। भवतः पुत्रस्य नाम किमस्ति? मम पुत्रस्य नाम रामः, मम पुत्रिकायाः नाम सीता, तथैव मम पत्न्याः नाम भारती, तथैव वदतु। अस्तु, धन्यवादः महोदय। अत्र राजगोपालन् महोदयम् अहम् आह्वयामि। महोदय कृपया आगच्छन्तु। नमो नमः, सर्वेभ्यः नमो नमः। क्षम्यतां, वैरल ज्वरस्य शीतस्य कारणात् मम स्वरः उत्तमः नास्ति, क्षम्यताम्। स्वपरिचयं महोदय। चिन्ता मास्तु महोदय, यदि आरोग्यं सम्यक् नास्ति चेत् चिन्ता मास्तु। अहं वदामि, अस्माकम् आचार्येण भोजनविषये उत्तम उपदेशः। महोदय बहु स्वपरिचयं धन्यवादः। ददातु। श्रूयते वा? स्वपरिचयम्। अच्छा, स्वपरिचयः। सर्वेभ्यः पुनः एकवारं नमो नमः। मम नाम वासुदेव राजगोपाल अय्यङ्गार्। अहं वरिष्ठ R&D वैज्ञानिकः अस्मि, सेवानिवृत्तः अस्मि। परमाणु ऊर्जा विभागे कार्यं कृतवान्। गत 5-6 वर्षे वेद, संस्कृत, वेदांग इत्यादि विषये कक्षायां चालयामि, पाठितवान्। मम अभिप्राये अस्माकं मित्र APH राव गारु सम्यक् उक्तवान्। अस्माकम् आचार्येण भोजनविषये उत्तम उपदेशं दत्तवान्। बहु बहु धन्यवादः। अहं युवानां, केषाञ्चन वृद्धानामपि भोजनस्य सेवनादिषु प्रतिबन्धेषु मम मतम् अनुभवान् च साझां कर्तुम् इच्छामि। आधुनिककाले यदि कोऽपि आहारविशेषज्ञ सहस्राणि रूप्यकाणि स्वीकृत्य शरीरस्य वजनं न्यूनीकर्तुम् उत्तम
चयापचयम् इत्यादीनि न्यूनीकर्तुं व्यत्यस्त उपवासस्य अनुसरणं कर्तुं सूचयति तर्हि सर्वे करिष्यन्ति। परन्तु यदि गृहे कोऽपि वृद्धः मासे विशिष्टदिनेषु उपवासम् अनुसृत्य कतिपयानि आदतय परिहरन्तु इति वदति तर्हि कोऽपि न श्रोष्यति। मया मम 14 जीवने दृष्टुं यत् बहवः अब्राह्मणाः क्षम्यताम् शनिवासरे वा मंगलवासरे वा शुक्रवासरे वा अशाकाहारी भोजनं न इति कठोररूपेण वदन्ति। तेषां बन्धुजनाः च तिथिदिनानि अपि। परन्तु अस्माकं केचन शिक्षिताः युवान् बहु विवादं कुर्वन्ति, यत् इच्छन्ति तत् कुर्वन्ति च। शनैः शनैः आधुनिकतया नाम्ना अस्माकं संस्कृतिः नष्टा भवति इति अहं चिन्तयामि। तथा च युवान् कदापि भोजनस्य वा निद्रायाः वा प्रजननस्य सर्वे अर्थं जानन्ति इति अहं चिन्तयामि। वा समयस्य स्थानस्य प्रतिबन्धस्य च विषये न श्रुतवन्तः। अतः एतादृश आदतयः दीर्घकालं यावत् बौद्धिकतां प्रज्ञां सुस्वास्थ्यं तयं च न्यूनीकरोति। केवल ईश्वर एव तान् बोधयितुं शक्नोति। मम अभिप्रायः किञ्चित् वेदविषये वेदभोजनं वैदिकपरम्परायां वेदभोजनं सम्यक् भाषणम्। आहार इति पवित्रं पदार्थम् अस्ति, ये सर्वे जानन्ति। ब्रह्माण्डीयम् आध्यात्मिकं च अत्यन्तं प्राण उपनिषदेषु दिव्य पदार्थ प्रथम अन्न पवित्रं सामाजिकं च भवति। वैदिक मनुष्य अन्नं समं ब्रह्म कृतवान्। देवानां च यज्ञः अपि आसीत्। अन्नं प्रजापति तथा दाहकम् अन्नं पूज्यते। मम विचार किञ्चित् विभिन्न अस्ति। आधुनिककाले किं करणीयम्? Whether we should go with the rituals what our forefathers have told, or should we go with the trend? But what I am feeling, मैं क्या सोचता हूं कि ये पूर्णतः हम लोग अपने रिचुअल को तो फॉलो नहीं कर पाएंगे, क्योंकि नौकरी करनी है, मीटिंग मॉर्निंग में रहेगा, कभी शाम को रहेगा, आफ्टरनून में रहेगा, सबको व्यवसाय तो करना ही पड़ेगा। एंड ये भी नहीं कह सकते कि मैं ये करने के बाद ही कुछ करूंगा, वो भी नहीं कर सकते। यही कहूंगा वही कहूंगा भी नहीं बोल सकते। बट एक व्हाट आई वांट टू से इज दैट at least as elders, now also I'm seeing 21 persons are participating as of now. 21 लोग इसमें भाग लिया हुआ है। कितने लोग हम लोग इसमें युवा है, युवती है, सभी लोग बुजुर्ग है। क्या हम ये सब जानने के बाद हमारे जीवन में अगर उसको उपयोग में लाने से क्या वो इम्पोर्टेंट है, या हमारे युवक लोगों को, युवती लोगों को पढ़ाना? हमारे APH राव गौरव कितने बार मैसेज भेजते हैं, ऐसी एक भी ग्रुप नहीं है जहां पे उन्होंने 4 दिन पहले, 3 दिन पहले, 2 दिन पहले, बस ये सेंडिंग रिपीटेडली, बट स्टिल आई हार्डली सी द person crossing 50 or 60 because our membership is very high. Even the genuine members of different committees participate, that itself will cross 50. Okay, but I don't know. This is one thing we have to note. Another thing, whatever we are learning, how much we are able to execute in our own life, in our own family. Ramanujacharya used to say, our Acharya also, Vashishta Advaita,
What he says, if you preach or somebody out to thousands, thousands need not follow. Even 1 among 1,000 follows, that is very good. In that one also, if we can propagate to at least 1% ahead, that itself is a good for a Kali Yuga. But what I feel, VSS, one of the pioneering group, इतना अच्छा group है. It is one of the divine group with lot of effort. It has been organized, coordinated, specialist lectures have been called. What else? And totally free, totally free. I don't know. Is it because that it is free that nobody participates regularly? क्या इंडिया का इंडियंस का एक थिंकिंग है, मैं 1,000 रुपया दे के आऊंगा कोई एक्सरसाइज रूम में तो जो रोज जाएंगे वो टाइम पे, बिकॉज इट इज फ्री, इट इज टेकन फॉर ग्रांटेड. आई डोंट नो व्हाट इज गोइंग ऑन, बट बेसिकली मेरा आप लोगों से विनंती है, मैं इसलिए हिंदी, इंग्लिश, संस्कृत सभी भाषा में बोल रहा हूँ कि जिसको जो भी समझ में आए इतना सोच ले कि our effort should be totally to contribute to the aims and objectives of the VSS as committee members, and at the same time as a responsible citizen of India, and that too from the Vaidikacharya Parampara. Our job is to see that at least in our family and nearby relations, or just next door or somewhere, whosoever is coming in contact, to follow, join this group, make them understand, spend 1 hour, 1.5 hours. Who will get the chance to hear from a great scholar like our Acharya Narendra Kapreji? How much punya we should have done to hear from his words, from his mouth. Somehow, हम ना जानामि. Anyway, पुनः एकवारं मम हार्दिक अभिनन्दनं स्वीकृत्य अहं मम वार्तानि स्टाप् चेयामि. धन्यवादः महोदय, धन्यवादः. भवान् अति आरोग्यं सम्यक् नास्ति, किमपि तथापि उक्तवान्. धन्यवादः. Please take rest. Anyway, I, with great difficulty, just now I came up the hospital, then immediately I thought that I should not miss it, because if I miss even one lecture of our group, I feel so sad, because it's once in a week only. You are not getting every day, is it not? But I feel really sorry, Rao Garu. Please make it in such a way that at least when we are having 10 committees and 20 committees and 20 groups, 5, 10 groups, at least those who are there in that group, VSS boards, let them at least attend at least. It has become an ornamental. I'm very sorry. I am a little bit pungent in my expression because I'm an old timer. I don't go with the mass. Please take care. Make everybody. And our other Anand Kumar ji, every time he is organizing and wonderfully is conducting. And he was also my teacher. His wife was an excellent teacher for me. Really, I remember all of you. I don't know when I can come to even Narendra Kapreji very frequently. He talks to me, discusses with me. I don't know when I can come to Hyderabad and meet you all. But really, wonderful, wonderful service. Okay, we cannot make a big lake out of our effort. At least let us make drop by drop, drop by drop. Let us make enrich our sanskaram, and hope that in future everybody should start speaking little bit, as you said. See, theoretically everything is known. I'm telling you, there are so many. This is in the in-house group, because you can stop the recording also. Those who have passed even COVID, they have joined my class. I'm telling you why. Reason is that they say, because we want to speak what is the construction. I said, don't go by theory. Straightly start with your day-to-day affairs, as you have said correctly. Namaskar, Mahoday. Yes. Then you say, today I want to talk this one. You say, aham adya ya vishaye vaktumichami. Why you think in Kannada, Tamil, Hindi, Marathi, Telugu, then you try to translate, then you start speaking. Gone case everything.
You speak one word, two word, and this I feel that in Sanskrit Bharati, as a senior most faculty, both of you, all of you are there, many of them. Please insist and teach only in Sanskrit media, because I learned French only because they were teaching me only in French only, no English, nothing. But body language they used to say. That is what I adopt in my classes when I'm teaching Sanskrit, especially for even foreigners. I'm telling you, I'm having so many candidates. Till now, I taught more than 960 or so all over the world, and many of them have passed your courses also or Sanskrit Bharati. But I tell them, you passing and getting 95% mark in any certificate, I am not happy. Instead, you talk for 2 minutes, 5 minutes, and make it that your son and daughter speak in the house. That is your certificate. अस्तु Anyway, I Yeah. don't know. I may Mahoday. be a pungent and critic in my way of expression because I love my Sanskrit Bharati. I love you all, and I love my kids. I love my nation. I want that a day should come when this in Angle, what I am speaking should go off from my own mouth and it becomes totally Sanskrit. This is what I wish. At least in another few decades or in 1 or 2 decades, it will go off with all your efforts. Thanks a lot to one and all who are there in this Mahoday. group, in different Dhanyawad. committee. And I wish once again, at next meeting onwards, Saturday, Sunday, we should get at least 100 candidates. Because the effort of every lecturer feels very happy when the class is filled. Ananda Kumarji knows, you know, and I as a teacher, we know that when the absentees are more, then half of your energy goes off. Anyway, Astu thanks a lot. Pune ekavaram mama hardik धन्यवादः. अस्तु महोदय धन्यवादः. कृष्णन् केतडपट्टि मम नाम कृष्णन्. महोदय वदन्तु. मम नाम कृष्णन्. अहं निवृत्तः. अहम् इंजिनियर् आसाम्. अहं 50तमवर्षः. नमस्कारः. भवान् कुत्र वसति महोदय? कृष्ण महोदय, भवान् कुत्र वसति? कुत्र वसति? चेन्नई नगर में वसति. चेन्नई नगर में अहं चेन्नई नगरे वसामि. अहं चेन्नई नगरे वसामि. चेन्नई नगरे वसामि. भवान् इंजिनियर् तन्त्रज्ञः आसीत् खलु? इलेक्ट्रिकल इंजिनियर्. विद्युत् तन्त्रज्ञः कार्यं कृतवान्. रिफैनरी कार्यालये कार्यं कृतवान्. रिफैनरी कार्यालये कार्यं कृतवान्. चेन्नई नगरे कार्यं कृतवान् वा? कुत्र कार्यं कृतवान्? बॉम्बे, मुम्बै नगरे कार्यं कृतवान्. अस्तु, मुम्बै नगरे कार्यं कृतवान्. इदानीं चेन्नई नगरे वसति. इदानीं चेन्नई नगरे वसामि. अस्तु, उत्तममस्ति महोदय. प्रयोगं सम्यक् वदति. भवान् सम्यक् वदति. प्रतिवारम् आगच्छतु. वयं सम्भाषणं कुर्मः. सौलभ्यं सम्भाषण अभ्यासं कुर्मः. प्रतिवारम् आगच्छतु इति मम प्रार्थना. कृष्णन् महोदय धन्यवादः. नमस्कारः. अनन्तरम् अन्य कोऽपि अस्ति वा? अस्तु, नो चेत् महोदय समापनं कुर्मः वा? कुर्मः. किमपि 4-5 वाक्यानि लिखित्वा आगच्छतु. लिखित्वा पठतु. चिन्ता मास्तु. सत्यं. लिखित्वा आगच्छतु. अस्तु, सर्वेभ्यो धन्यवादाः. कृपया पुनः एकवारं वदामि, आगामि रविवासरे अवश्यं संस्कृतमाध्यमे सम्भाषणं कुर्मः इति. अस्तु, धन्यवादः. समापनं कुर्मः. स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः. गोब्राह्मणेभ्यः शुभमस्तु नित्यं.
लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः, पृथिवी सस्यशालिनी, देशोऽयं क्षोभरहितः। लोकाः समस्ताः सुखिनो भवन्तु। अपुत्राः पुत्रिणः सन्तु, पुत्रिणः सन्तु पौत्रिणः, अधनाः सधनाः सन्तु, जीवन्तु शरदां शतम्। सत्यं वद, धर्मं चर, स्वाध्यायान्मा प्रमदः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः अस्तु। धन्यवादः। अहम् अस्माकं डॉक्टर बाबू महोदयम् आह्वयामि। महोदय कृपया आगच्छन्तु। जनगणमन गीतं कृपया गायन्तु। अस्तु। जनगणमन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंध गुजरात मराठा द्राविड उत्कल वंग, विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा। तव शुभ नामे जागे, तव शुभ आशीष मागे। गाहे तव जय गाथा, जनगण मंगलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे जय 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 हे। अस्ति। धन्यवादाः।